एकदा वेदनिधिः कश्चित् महर्षिं व्यासं परिपृष्टवान्, भगवन् मानवाः भवता भृशम् उपकृताः, समग्रं वेदं नैको धर्तुम् अलम् इति, सः शाखा विशाखासु विभक्तः भवता। यज्ञोपयोगञ्च लक्षीकृत्यापि वेदव्यवस्था कृता, महाभारतं पुराणानि च ग्रथितानि। वेदवचसां परं तात्पर्यं विज्ञापयितुं ब्रह्मसूत्राणि गुम्फितानि। एवं भवता आब्रह्मविज्ञानम्, आकीटपतङ्गादिज्ञानञ्च, प्रकृतिम् आरभ्य कणान्तञ्च ज्ञानकरो जनसमाजाय वितीर्णः। एतत् अहं विविदिशामि यन्मानवः कथङ्कारं भवद्विषये स्वीयम् आधमर्ण्यं कृतज्ञताञ्च प्रकाशयेत्, श्रद्धा सुमनांसि च कथं समर्पयेत् इति। तदा भगवान् व्यासः स्मयमानः एव बभाषे। पण्डितश्रेष्ठ, एकस्याः व्यक्तेः मूर्तेः वा पूजया न मे प्रीतिः भविता। संसारेषु वर्तमानेषु सर्वेषु धर्मेषु संप्रदायेषु निखिलेषु आचार्येषु च विद्यन्ते मे अंशाः। अतः स्वस्य स्वस्य गुरूणां पूजा एव भवति मे पूजा। पूजा इयम् आषाढपूर्णिमायाः दिने, तन्नाम श्रावणात् पूर्वमेव भवितुम् अर्हति इति। तस्मात् दिनात् आषाढपूर्णिमा व्यासपूर्णिमात्वेन गुरुपूर्णिमा इति तस्य दिनस्य अपरं नाम आचर्येत्।